नमो नमः सर्वेभ्यः सुहृद्भ्यः। विगते पाठे क्रियचानुप्रयुज्यते लिटि इति सूत्रस्य व्याख्या विहिता। कथं तेन सूत्रेण न केवलं क्रियधातोः अपितु भूधातोः असधातोश्च लिट् परस्य अनुप्रयोगो भवति। एवं च आमन्तात् एधाम् इत्यस्मात् क्रियचानुप्रयुज्यते लिटि इति सूत्रेण क्रेलिट् भूलिट् अस्लिट् इति एतेषां त्रयाणां पर्यायेण अनुप्रयोगे कृते सति रूपं जातम् एधाम क्रीलिट् एधाम भूलिट् एधाम आस्लिट्। अग्रे प्रक्रिया वक्तव्या। तत्र एधाम क्रीलिट् इत्यत्र लिटः स्थाने तिङादेशः प्राप्तः। स च क्रियधातोः ङित्वात् स्वरितइन्तः कर्तृभिप्राये क्रियाफले इत्यनेन आत्मगामिनी क्रियाफले आत्मनेपदम् अपि प्राप्तम्, परगामिनी क्रियाफले परस्मैपदम् अपि प्राप्तम्। किन्तु अत्र उभयथापि अर्थात परगामिनी क्रियाफले अपि आत्मगामिनी क्रियाफले अपि आत्मनेपदम् एव इष्टम्, न तु परगामिनी क्रियाफले परस्मैपदम्। तदर्थं व्यवस्थां विधातुं सूत्रम् उपस्थापयति। किं तत् सूत्रम्? आम् प्रत्ययवत् क्रियोऽनुप्रयोगस्य। आम् प्रत्ययवत् इति अव्ययम् प्रथमैकवचनान्तम्, क्रियः अनुप्रयोगस्य इति द्वे अपि षष्ठ्यन्ते पदे स्तः। अनुदात्तङित आत्मनेपदम् इति सूत्रात् आत्मनेपदम् इति पदम् अनुवर्तनीयम्। एवं च सूत्रस्य अस्य अर्थो भवति आम् प्रत्ययो यस्मात् इति अतद्गुण संविज्ञानो बहुब्रीहि। आम् प्रकृत्या तुल्यम् अनुप्रयोज्यमानात् क्रियः अपि आत्मनेपदं स्यात्। अर्थलाभः कथं जायते अस्य सूत्रस्य? स्पष्टयितुं ग्रन्थकारः आह आम् प्रत्ययवत् इति पदे आम् शब्दस्य प्रत्यय शब्देन सह कर्मधारय समासो न विज्ञातव्यः। यतोहि तथा सति इष्टार्थलाभो न भविष्यति। यदि आम् प्रत्यय शब्दे विग्रहः क्रियते आम् चासौ प्रत्ययः आम् प्रत्ययः तेन तुल्यम् आम् प्रत्ययवत्, तदा अर्थो भविष्यति यथा आम् इति प्रत्ययात् आत्मनेपदं भवति तथा अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदं स्यात्। परन्तु अयम् अर्थो न युज्यते, यतोहि आम् रूपात् प्रत्ययात् तु आत्मनेपदं वा परस्मैपदं वा किमपि न भवति। आत्मनेपद संज्ञकाः परस्मैपद संज्ञकाः वा प्रत्ययाः आदेशाः भवन्ति लस्य स्थाने। लकाराः भवन्ति धातोः
आम प्रत्ययात लकारस्य उत्पत्तिर्न भवति, लकारस्य अभावात् परस्मैपद संज्ञकाः वा आत्मनेपद संज्ञकाः वा लादेशाः तिङादेशाः अपि न भवन्ति। अतः यथा आम प्रत्ययात् आत्मनेपदं तथा क्रियः अपि आत्मनेपदं स्यात्, अयम् अर्थो भवितुं नार्हति। अतः आम प्रत्ययवत् इति पदे कर्मधारयो न विज्ञातव्यः। तर्हि कः समासः? तदर्थम् उक्तम् अत्र बहुव्रीहि समासः अस्ति। बहुव्रीहि समासस्य विग्रहः कः अस्ति? आम प्रत्ययो यस्मात्, यस्मात् प्रकृतिभूतात् धातोः स धातुः। बहुव्रीहेः अन्य पदार्थः, बहुव्रीहि लभ्यः अन्य पदार्थः कः? धातुः। कः धातुः? यस्मात् धातोः प्रकृतिभूतात् आम प्रत्ययो विहितो भवति, स धातुः। आम प्रत्यय शब्दस्य विग्रहः अस्ति। कीदृशः विग्रहः अस्ति? आम प्रत्ययो यस्मात्। अस्मिन् विग्रहे आम शब्दस्य प्रत्यय शब्दस्य च द्वयोरपि प्रथमान्तयोः बहुव्रीहि समासः अस्ति अनेकमन्य पदार्थे इति सूत्रेण। बहुव्रीहिणा अन्य पदार्थो लभ्यते। अन्य पदार्थः कः? धातुः। अतः आम प्रत्यय शब्दस्य अर्थो जातः आम यः प्रत्ययः तस्य प्रत्ययस्य प्रकृतिभूतो धातुः। यस्मात् धातोः आम प्रत्ययः विधीयते स धातुः। धातुरेव आम प्रत्यय शब्दार्थः, न तु प्रत्यय विशिष्टः। प्रत्यय विनिर्मुक्तः धातुरेव केवलः। यतो हि अत्र यः बहुव्रीहिरस्ति स अतद्गुण संविज्ञानो बहुव्रीहिरस्ति। बहुव्रीहिः द्विविधः, तद्गुण संविज्ञानः अतद्गुण संविज्ञानश्च। सर्वादीनि सर्वनामानि इति सूत्रे भवद्भिः पठितम् एव स्यात्। सर्वः आदिः येषां तानि सर्वादीनि इति तद्गुण संविज्ञानो बहुव्रीहि। तत्र तद्गुण संविज्ञानः वर्तते। अत्र आम प्रत्यय शब्दे अतद्गुण संविज्ञानः बहुव्रीहि वर्तते। कः अर्थः तद्गुण संविज्ञानस्य? कश्च अर्थः अतद्गुण संविज्ञानस्य इत्यपि यत्र प्रसंगवशात् संक्षेपेण ज्ञातव्यम्। तद्गुण संविज्ञान शब्दे समास विग्रहो बोधव्यः। कः समास विग्रहः? तस्य, तस्य इत्यस्य अर्थः अन्य पदार्थस्य बहुव्रीहि लभ्यस्य। बहुव्रीहि लभ्यः कः? अन्य पदार्थः। तस्य अन्य पदार्थस्य गुणाः अर्थात विशेषणानि कानि? समस्यमान पदार्थाः वर्ति पदार्थ रूपाणि। अन्य पदार्थः विशेष्यो भवति, समस्यमान पदार्थाः तं प्रति विशेषणानि भवन्ति। तस्य अन्य पदार्थस्य गुणाः अर्थात विशेषणानि यानि वर्ति पदार्थ रूपाणि तानि संविज्ञायन्ते यत्र यस्मिन् बहुव्रीहौ क्रियान्वयितया कार्यान्वयितया विज्ञायन्ते। क्रियायां कार्ये वा अन्वयो भवति। येषां
समस्यमान पदार्थानां यत्र स्वबहुव्रीहिः उच्यते तद्गुण संविज्ञानः। न तद्गुण संविज्ञानः इति अतद्गुण संविज्ञानः। अर्थात यत्र बहुव्रीहेः अर्थः यः अन्य पदार्थः तस्य विशेषणानि यानि वर्ति पदार्थ रूपाणि तेषां क्रियान्वयितया विज्ञानं न भवति। क्रियायां कार्ये वा अन्वयो न भवति। स्वबहुव्रीहिः अतद्गुण संविज्ञानः। चित्रगुः शब्दः बहुव्रीहिरस्ति। चित्राः गावः सन्ति यस्य स चित्रगुः। चित्रगोस्वामी। तत्र तद्गुण संविज्ञानः अस्ति अतद्गुण संविज्ञानो वा अस्ति। उदाहरणेन जानन्तु यदि उच्यते चित्रगुम् आनय तदा कः आनीयते? चित्रगु शब्दे यः बहुव्रीहिः तद्बोध्यः यः अन्य पदार्थः पुरुषः देवदत्तादिः स आनीयते अथवा चित्राः गावः आनीयन्ते अथवा चित्रैः गोभिः अथवा चित्राभिः गोभिः सह पुरुषोऽपि आनीयते। कस्य आनयनं भवति? पुरुषस्यैव। चित्रगुम् आनय इत्युक्ते चित्राणां गवां यः स्वामी पुरुषः बहुव्रीहि लभ्यः अन्य पदार्थः सः पुरुषः एव आनीयते। तत्र अन्य पदार्थस्यैव क्रियायाम् अन्वयो भवति न तु समस्यमान पदार्थयोः। चित्र पदार्थ गो पदार्थयोः आनयन क्रियायाम् अन्वयो नास्ति। चित्र गो सहित पुरुषस्य आनयनं न भवति। अतः तत्र कः समासः? अतद्गुण संविज्ञान बहुव्रीहिः समासः। तथैव अत्र आम प्रत्यय शब्दे यदि उच्यते लंब कर्णम आनय, लंबौ कर्णौ यस्य स लंब कर्णः पुरुषः तं पुरुषं लंबोदरं लंबः उदरः यस्य स लंबोदरः तं लंबोदरम् आनय। इत्युक्ते सति कस्य आनयनं भवति? लंब कर्ण रहितस्य पुरुषस्य अथवा लंब कर्ण सहितस्य पुरुषस्य? लंबोदर विशिष्टस्य पुरुषस्य न तु लंबोदर रहितस्य पुरुषस्य। तत्र तद्गुण संविज्ञानः अस्ति। यतोहि समस्यमान पदार्थ सहितस्य अन्य पदार्थस्य तत्र क्रियायाम् अन्वयो भवति। तथा सर्वादीनि सर्वनामानि इत्यत्र सर्वादीनि पदे समासः अस्ति। सर्वः आदिः येषां तानि सर्वादीनि। तो तत्र सर्व शब्द सहिताः ये समुदाय घटकाः सर्वादिगण पठिताः शब्दाः सन्ति तेषां सर्वनाम संज्ञा भवति न तु सर्व शब्द रहितानां। यदि अतद्गुण संविज्ञानः स्यात् तर्हि शब्द शब्दस्य सर्वनाम संज्ञायाम् अन्वयो न भवेत्। किन्तु तत्र तद्गुण संविज्ञानस्य आश्रयणात् सर्वस्यापि सर्वनाम संज्ञा सिद्धा भवति। सर्व शब्द घटितः
यह समुदायः सर्वादि शब्द संघातः तस्य बोधो भवति बहुव्रीहि समासेन। समुदायस्य क्वचिदपि सह प्रयोगाभावात् समुदायस्य तु संज्ञा नेष्टा, अतः सा संज्ञा समुदायावयवस्य प्रत्येकम् अवयवस्य सर्वादेः भवति। यथा विश्वादीनां भवति अवयवानां तथैव सर्वशब्दस्यापि भवति। अत्र आम प्रत्यय शब्दे यह बहुव्रीहि समासः वर्तते, सः तद्गुण संविज्ञानः अस्ति अतद्गुण संविज्ञानो वा अस्ति। उक्तम् आम प्रत्ययो यस्मात् इति अतद्गुण संविज्ञानो बहुव्रीहि। अत्र अतद्गुण संविज्ञानः अस्ति। आम प्रत्ययः यस्मात् प्रकृतिभूतात् शब्दात् धातुरूपात् सः धातुः, अर्थात आम प्रत्ययस्य प्रकृति यह धातुः सः धातुः अन्य पदार्थः केवलं तस्यैव अन्वयो भवति कार्ये, न तु तं प्रति विशेषणानि यानि वर्ति पदार्थ रूपाणि ये समस्यमान पदार्थाः तेषाम् अन्वयो न भवति। अतः आम प्रत्यय सहितः धातुः इति नार्थः, अपितु आम प्रत्ययस्य प्रकृति रूपः यः केवलो धातुः अयम् अर्थः जायते। स्पष्टं जातम्। तर्हि आम प्रत्यय शब्दात् तृतीयांतात् इवार्थे वतिः प्रत्ययो भवति। आम प्रत्ययेन इव इति आम प्रत्यय वत् तेन तुल्यं क्रिया चेत् वतिः इति सूत्रेण तृतीयांतात् वतिः प्रत्ययो भवति। वति प्रत्ययांताः शब्दाः अव्ययसंज्ञकाः भवन्ति। ब्राह्मणेन तुल्यः ब्राह्मणवत् तथा आम प्रत्ययेन तुल्यः आम प्रत्ययवत्। एवं प्रकारेण आम प्रत्ययवत् इति शब्दस्य कः अर्थः जातः? आम प्रकृत्या तुल्यम्। आम प्रकृत्या अयम् अर्थः अस्ति तद्गुण संविज्ञानस्य आश्रयणात्। प्रत्यय विनिर्मुक्तः यः आम प्रत्ययस्य प्रकृतिभूतः शब्दः अर्थात् धातुः तेन धातुना तुल्यम्। आम प्रकृत्या तुल्यम् किं भवति? अनुप्रयुज्यमानात् क्रियः। अयम् अर्थः अस्ति अनुप्रयोगस्य क्रियः अनयोः पदयोः। अनुप्रयोग शब्दे कर्मणि घञ् प्रत्ययो ज्ञातव्यः। अनुप्रयुज्यते इति अनुप्रयोगः। तत्र या षष्ठी सा पंचम्यर्थे ज्ञेया। अनुप्रयोगस्य अर्थात् अनुप्रयोगात्, अनुप्रयोगात् अर्थात् अनुप्रयुज्यमानात्। कस्मात्? क्रियः। अनुप्रयुज्यमानः यः क्रिय धातुः। तस्मात् धातोः विहितस्य लकारस्य स्थाने आत्मनेपद संज्ञकाः आदेशाः भवन्ति अथवा परस्मैपद संज्ञकाः आदेशाः भवन्ति। तत्र उच्यते आम प्रकृत्या तुल्यं भवति। आमः प्रकृतिः यः धातुः सः धातुः यदि आत्मनेपदी वर्तते तर्हि क्रियः अपि आत्मनेपदं भवति। कर्तृगामिनी क्रियाफले वा परगामिनी क्रियाफले वा उभयत्र। कर्तृगामिनी क्रियाफले तु आत्मनेपदं स्वरितहितः इति प्राप्तमेव आसीत्। अस्य सूत्रस्य का आवश्यकता?
इदम सूत्रम अस्ति परगामिनी क्रिया फलेपि आत्मनेपद विधानार्थम आत्मनेपदम भवति कदा भवति यदा आम प्रत्ययस्य प्रकृति यो धातु स धातु आत्मनेपदे पदी अस्ति तदा सूत्र से अर्थ स्पष्ट जाता। आम प्रकृत्या तुल्यम अनुप्रयुज्यमानात् क्रियोपि आत्मनेपदम स्यात्। एवं च अत्र एधाम क्री लिट् अत्र आम प्रत्ययस्य प्रकृतिभूतः धातुः अस्ति एध धातुः स एध धातुः अनुदात्तेत वर्तते अनुदात्तेत्वात् आत्मनेपदी वर्तते। अतः यथा एध धातोः विहितस्य लस्य स्थाने आत्मनेपद संज्ञका एव आदेशाः भवन्ति तथैव अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदम् एव भवति परगामिनी क्रियाफलेपि आत्मगामिनी क्रियाफलेपि इति सूत्रस्य अर्थः संजातः। परन्तु पुनरपि संदेहः संशयो वा जिज्ञासा वा वर्तत एव यत् इदि ऐश्वर्ये धातुः वर्तते स परस्मैपदी अस्ति इजादिः अस्ति गुरुमान् अपि वर्तते इदित्वात् नुमागमो भवति इजितोनुम धातोः इन्द धातुर्भवति तत्र नकार दकारयोः संयोगः वर्तते तस्मिन् संयोगे परे इकारः गुरुः भवति संयोगे गुरु इकारः इच अपि वर्तते अतएव इन्द धातुः इजादिः अस्ति इकारः संयोग पूर्वकत्वात् गुरुः अस्ति अतः गुरुमान् वर्तते ऋच्छ भिन्नः वर्तते तस्मात् इजादेश्च गुरुमतो नृच्छः इति आम प्रत्ययो भवति आम प्रत्यय कृते इन्दाम इति रूपं जायते शुभन्तं तस्मात् क्रेचानुप्रयुज्यते लिति इत्यनेन क्रीलिट् इत्यस्य अनुप्रयोगो भवति इन्दाम क्रीलिट्। अत्र क्री धातोः परगामिनी क्रिया फले तो परस्मैपदम स्यात् परंतु आत्मगामिनी क्रिया फले स्वरितहितः कर्तृभिप्राये क्रिया फले इति सूत्रेण आत्मनेपदं प्राप्तं भवेत्। तस्य निवारणं तु अनेन सूत्रेण कर्तुं न शक्यते। आम प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यनेन तु उच्यते यथा आम प्रत्यय प्रकृति आत्मनेपदी अस्ति तथा अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदं भवति। अत्र तु इन्दाम चकार इत्यत्र आम प्रत्ययस्य प्रकृतिः इन्द धातुः आत्मनेपदी नास्ति अतः इदं सूत्रं तु न प्रवर्तते। तथा किं भविष्यति स्वरितहितः इति सूत्रेण कर्तृगामिनी क्रियाफले आत्मनेपदं भविष्यति भवितुं वा अर्हति किं भवति आत्मनेपदं न वा भवति। तत्समाधानार्थं ग्रंथकारेण उच्यते इह पूर्ववत् इत्यनुवर्त्य वाक्य भेदेन संबध्यते। इह अस्मिन् सूत्रे आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रे पूर्ववत् इति शब्दस्य अनुवृत्तिः कर्तव्या। पूर्ववत् सनः इति सूत्रात् सूत्रं वर्तते पूर्ववत् सनः तस्मात् सूत्रात् पूर्ववत् इति पदस्य अनुवृत्तिः क्रियताम्। तेन किं भविष्यति उच्यते वाक्य भेदेन संबध्यते। तेन द्वितीयं वाक्यं संपत्स्यते। एकं वाक्यं तु इदमस्ति आम प्रत्ययवत्
अनुप्रयोगस्य क्रियः अर्थात आम प्रकृत्या तुल्यम अनुप्रयुज्यमानात् क्रियः आत्मनेपदं भवति इति एकं वाक्यं जातम्। पूर्ववत् इत्यनुवर्त्य पुनः द्वितीयं वाक्यं विधातव्यम्। पूर्ववत् क्रियोनुप्रयोगस्य अर्थात पूर्ववत् अनुप्रयुज्यमानात् क्रियः इदं वाक्यं किमर्थम्? पूर्वः का स एव आम प्रत्ययस्य प्रकृतिः यः धातुः स एव पूर्वः। पूर्वो यो धातुः तेन तुल्यं पूर्ववत् अनुप्रयुज्यमानात् क्रियः पूर्ववत् आत्मनेपदं भवति तर्हि स एव अर्थः जातः। यह पूर्ववाक्यस्य गम्य ज्ञायते। आम प्रत्ययवत् क्रियोनुप्रयोगस्य इति वाक्यस्य यः अर्थः आम प्रकृत्या तुल्यम् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात् स एव तु अर्थः अस्यापि वाक्यस्य अस्ति। पूर्ववत् क्रियोनुप्रयोगस्य पूर्वः कः आम प्रत्ययस्य प्रकृतिः तद्वत् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं स्यात्। अर्थे तु कोऽपि भेदो न दृश्यते द्वयोः वाक्ययोः। किमर्थम् इदं वाक्य भेदकरणं द्वितीयं वाक्यं किमर्थम् अस्ति इति शंकायाम् उच्यते। पूर्ववत् इत्यनुवर्त्य वाक्यभेदेन संबध्यते पूर्ववद् एव आत्मनेपदम् न तु तद् विपरीतम् अर्थात नियमार्थम इदं वाक्यम्। यदि पूर्वो धातुः आम प्रत्यय प्रकृतिः आत्मनेपदी वर्तते तदैव अनुप्रयुज्यमानात् क्रियः आत्मनेपदं भवति। यदि पूर्वो धातुः आत्मनेपदी नास्ति तर्हि अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदं न भवति। कर्तृगामिनी क्रियाफलेपि न भवति। अर्थात पूर्व धातुः यदि परस्मैपदी वर्तते तर्हि क्रिय धातुः अपि परस्मैपदम् एव भवति। पूर्व धातुः आत्मनेपदी वर्तते चेत् अनुप्रयुज्यमानात् क्रियः आत्मनेपदं भवति इति पूर्वस्य वाक्यस्य अर्थः। पूर्व धातुः यदि आत्मनेपदी नास्ति तर्हि अनुप्रयुज्यमानात् अपि आत्मनेपदं न भवति। पूर्ववदेव यथा पूर्वो धातुः परस्मैपदी यदि अस्ति तर्हि अनुप्रयुज्यमानात् अपि परस्मैपदं भवति। पूर्ववत् एव भवति आत्मनेपदं न तु तद् विपरीतम्। पूर्व धातु विपरीतम् आत्मनेपदं न भवति। यदि पूर्वो धातुः आत्मनेपदी नास्ति तर्हि अनुप्रयुज्यमानात् आत्मनेपदं न भवति। यदि पूर्वो धातुः परस्मैपदी वर्तते तर्हि अनुप्रयुज्यमानात् अपि परस्मैपदम् एव भवति। अतएव इन्दाञ्चकार इत्यत्र आमः प्रकृतिः इन्द धातुः परस्मैपदी अस्ति। अतएव अनुप्रयुज्यमानात् क्रियः आत्मगामिनी क्रियाफलेपि परस्मैपदम् एव भवति न तु स्वरितः इत्यनेन आत्मनेपदं भवति। एवं यदि आम प्रत्यय प्रकृतिः आत्मनेपदी तर्हि अनुप्रयुज्यमानात् क्रियः परगामिनी क्रियाफलेपि आत्मनेपदम् एव भवति। यदि आम प्रत्यय प्रकृतिः परस्मैपदी तर्हि अनुप्रयुज्यमानात् क्रियः आत्मगामिनी क्रियाफलेपि परस्मैपदम् एव भवति। प्रकृते एतद्धातुः आत्मनेपदी अस्ति। अतः एधाम इत्यस्मात् यः अनुप्रयोगः क्रिय लिट् तत्र लिटः स्थाने किं भवति आम प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यनेन आत्मनेपदं भवति। आत्मनेपदे प्रथम पुरुषैकवचने तादेशो भविष्यति तर्हि रूपं जातम् एधाम क्री त इति। अग्रे
तेन कर्तृगे फले इंदम चकार इत्यादौ न तं व्याख्याता इयं पंक्तिः कर्तृगे कर्तृगामिनी अपि फले क्रियाफले इंदाम चकार इत्यादि प्रयोगे तं माने अनुप्रयोज्यमानात् क्रिया धातोः आत्मनेपदं न भवति परस्मैपदम् एव भवति व्याख्या जाता अत्र एधाम इत्यस्मात् यह अनुप्रयोगः क्रीलिट् तत्र लिटः स्थाने आत्मनेपदे प्रथम पुरुषैकवचने तादेशे कृते सति रूपं जातम् एधाम क्रीत अग्रे का प्रक्रिया तत्र उच्यते लिटस्तजयोरेशिरेच अनेन सूत्रेण त प्रत्ययस्य स्थाने एष आदेशो विधीयते लिटः अर्थात लिडादेशयोः लिटः इत्यत्र या षष्ठी स्थान षष्ठी वर्तते अतः अर्थो भवति लिटः स्थाने यौ आदेशौ कौ तझौ तयोः तझयोः स्थाने एष इरेच इति एतौ आदेशौ क्रमेण भवतः त इत्यस्य स्थाने एष आदेशो भवति झ इत्यस्य स्थाने इरेच आदेशो भवति अत्र त अस्ति प्रथम पुरुषैकवचने तस्य त शब्दस्य स्थाने एष आदेशो भवति एषि षकारस्य संज्ञा वर्तते अतः षित् वर्तते एष आदेशः षित्वात् अनेकाल षित् सर्वस्य इत्यनेन सर्वादेशो भवति संपूर्णस्य त शब्दस्य स्थाने त शब्दे वर्णद्वयं वर्तते तकारः अकारश्च तकाराकारयोः समुदायस्य त शब्दस्य स्थाने एष आदेशो भवति एष आदेशे कृते किं रूपं जातम् एधाम क्री ए इति लिदादेशयोस्तजयोरेष इरेच एतौस्तः एकारोच्चारणं ज्ञापकं तङादेशानां टेरेत्वं न इति अत्र शंका भवितुम् अर्हति यत् एष आदेशः एकारान्तः किमर्थं कृतः इरेच आदेशः अपि एकारान्तः किमर्थं कृतः तर्हि कीदृशः आदेशः कर्तव्यः एष इत्यस्य स्थाने इष आदेशः कर्तव्यः इरेच इत्यस्य स्थाने इरिच आदेशः कर्तव्यः तेन किं भविष्यति अन्त्यस्य इकारस्य टित आत्मनेपदानां टेरे इति सूत्रेण एत्वे कृते तदेव रूपं भविष्यति यद् रूपम् एष आदेशं कृत्वा इरेच आदेशं कृत्वा साधयितुम् इष्यते तदेव रूपं सिद्धं भविष्यति इषि आदेशे कृतेपि इरिच आदेशे कृतेपि अतः अनयोः द्वयोरपि आदेशयोः एकारस्य उच्चारणं किमर्थम् अयं प्रश्नः वर्तते तस्य प्रश्नस्य उत्तरं दत्तम् एकारोच्चारणं ज्ञापकम् द्वयोः अपि आदेशयोः आचार्येण सूत्रकृता एकारस्य यत् उच्चारणं कृतं तेन एकारोच्चारणेन ज्ञापयति आचार्यः किं ज्ञापयति तङादेशानां टेरेत्वं न तङः स्थाने त आतां झ था शाथां ध्वम् इड्वहिमहिम् इत्येतेषां प्रत्ययानां स्थाने ये आदेशाः भवन्ति यथा अत्रैव तस्य स्थाने एष आदेशः झस्य स्थाने इरेच आदेशः तेषाम् आदेशानां टेः एत्वं टित आत्मनेपदानां टेरे इति सूत्रेण न भवति इति ज्ञाप्यते अतः यदि तस्य स्थाने इष आदेशः क्रियेत तर्हि तस्य इषः इकारस्य एत्वं न स्यात् तर्हि इष्टं रूपं न सिद्ध्येत् एवं झस्य स्थाने यदि इरिच आदेशः क्रियेत तर्हि तस्य इरेः अन्त्यस्य इकारस्य एत्वं न स्यात् तर्हि इष्टं रूपं
न सिद्धेत। तदर्थम आचार्येण एष इरेच हेतौ एकारान्तौ एव आदेशौ विहितौ। एकारोच्चारणस्य प्रयोजनं ज्ञातम्। भवतु नाम ज्ञापने कृते सति अत्र द्वयोरपि आदेशयोः एकारोच्चारणस्य सार्थक्यं जातं, किन्तु ज्ञापनस्य अस्य फलं किम्? किमर्थम् इदं ज्ञापनम्? एतद् ज्ञापयित्वा एकारोच्चारणं तु सार्थकं जातं, परन्तु एतस्य ज्ञापनस्य फलं किमस्ति? फलमपि वक्तव्यं। फलमुच्यते तेन डारौ रसां न। दुटः प्रथमस्य डारौ रसः, यथा परस्मैपदे तिप्तश्झि तेषां स्थाने क्रमशः डारौ रस एति आदेशाः भवन्ति। तथैव आत्मनेपदे अपि त आतां झ एतेषां स्थाने क्रमेण डारौ रस एति आदेशाः भवन्ति। यदि इदं ज्ञापनं न स्यात् तर्हि टित आत्मनेपदानां टेरे इति सूत्रेण ढादेशे कृते तत्र अवशिष्यते आकारः, तस्य आकारस्य एत्वं स्यात्। रौ आदेशे कृते तत्र औकारस्य एत्वं स्यात्। रसि आदेशे कृते तत्र टेः असः स्थाने एत्वं स्यात्। तर्हि अनिष्टरूपापत्तिः स्यात्। यदा एतद् ज्ञाप्यते तङादेशानां टेः एत्वं न, तदा डारौ रसः एते तङः आदेशाः सन्ति। अतः एतेषु आदेशेषु टेः एत्वं न भवति। तेन इष्टं रूपं सिद्ध्यति। एदिता एदितारौ एदितारः इति। अतः एकारोच्चारणस्य फलमपि अस्ति, अश्वांशे सार्थक्यमपि अस्ति। भवतु तर्हि रूपम् इदानीं जातमस्ति एधां क्री ए। अग्रे रूप साधनिका अग्रिमे पाठे वक्ष्यते। ओम शांति शांति शांति।